हृदयं परमं ब्रह्म हृदयं परमं तपः हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम् हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः हृदयात् प्रसरन्त्येषा नाड्यः सर्वगताः शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम् हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम् हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम् तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म हृदयं परमं तपः हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम् हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः हृदयात् प्रसरन्त्येषा नाड्यः सर्वगताः शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम् हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम् हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम् तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म हृदयं परमं तपः हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम् हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः हृदयात् प्रसरन्त्येषा नाड्यः सर्वगताः शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम् हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम् हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम् तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म
हृदयं परमं तपः हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम् हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः हृदयात् प्रसरन्त्येषा नाद्यः सर्वगता शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम् हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम् हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम् तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म हृदयं परमं तपः हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम् हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः हृदयात् प्रसरन्त्येषा नाद्यः सर्वगता शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम् हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम् हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम् तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म हृदयं परमं तपः हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम् हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः हृदयात् प्रसरन्त्येषा नाद्यः सर्वगता शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम् हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम् हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम् तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म हृदयं परमं तपः
हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते। हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम्। हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः। हृदयात् प्रसरन्त्येषा नाद्यः सर्वगता शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम्। हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम्। हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम्। तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म, हृदयं परमं तपः, हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते। हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम्। हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः। हृदयात् प्रसरन्त्येषा नाद्यः सर्वगता शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम्। हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम्। हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम्। तस्मात् हृदयरूपाय रुद्राय नमो नमः। हृदयं परमं ब्रह्म, हृदयं परमं तपः, हृदयं परमं ज्ञानं तस्मै श्रीगुरवे नमः। हृदये सर्वभूतानां वासो रुद्रस्य विद्यते। हृदयं सर्वविद्यानां हृदयं परमं शिवम्। हृदयं शिवरूपं तु हृदयं विश्वधारकम्। हृदयं सर्वदेवानां तस्मै रुद्राय नमः। यद्भूतं यच्च भव्यं च यच्च वर्तमानमेव च सर्वं हृदयसंस्थं तु तस्मै रुद्राय नमः। हृदये तिष्ठते नित्यसाक्षी सर्वशरीरिणः। हृदयात् प्रसरन्त्येषा नाद्यः सर्वगता शिवा। हृदयं सर्वतीर्थानां हृदयं सर्वयज्ञकम्। हृदयं सर्वलोकानां तस्मै रुद्राय नमः। हृदयं ध्यानरूपं तु हृदयं ज्ञानमुत्तमम्। हृदयं मुक्तिदं साक्षात् तस्मै रुद्राय नमः। न हृदयं विना रुद्रो न रुद्रं विना हृदयम्। तस्मात् हृदयरूपाय रुद्राय